अथ षट्चत्वारिंशत् सर्गः। तया परशु मुक्तस्तु कुपितो राघवानुजः, सौविकाङ्क्षन् भृशम् रामम् प्रतस्थे न चिरादिव। तदा साद्य दशग्रीवः क्षिप्रमन्तरमास्थितः, अभिचक्राम वैदेहीम् परिव्राजकरूपधृक्। श्लक्ष्णकाशाय संवीतः शिखी छत्री उपानहि, वामे चांसे वसज्याथ शुभे यष्टिकमण्डलु। परिव्राजकरूपेण वैदेहीमन्ववर्तत, तामास सादातिवलो भ्रातृभ्याम् रहिताम् वने, रहिताम् सूर्यचन्द्राभ्याम् सन्ध्यामिव महत्तमः, तामपश्यत्ततो बालाम् राजपुत्रीम् यशस्विनीम्, रोहिणीम् शशिनाहीनाम् ग्रहवद् भृषदारुणः, तमुग्रम् पापकर्माणम् जनस्थानगता द्रुमाः। सन्दृश्य न प्रकम्पन्ते न प्रभाति च मारुतः, शीघ्रश्रोताश्च तम् दृष्ट्वा वीक्षन्तम् रक्तलोचनम्। स्तिमितम् गन्तुमारेभे भयाद् गोदावरी नदी, रामस्य त्वन्तरम् प्रेप्सुर् दशग्रीवस्तदन्तरे। उपतस्थे च वैदेहीम् भिक्षुरूपेण रावणः, अभव्यो भव्यरूपेण भर्तारमनुशोचतीम्। अभ्यवर्तत वैदेहीम् चित्रामिव शनैश्चरः, सहसा भव्यरूपेण तृणैः कूप इवावृतः। अतिष्ठत् प्रेक्ष्य वैदेहीम् रामपत्नीम् यशस्विनीम्, तिष्ठन् सम्प्रेक्ष्य च तदा पत्नीम् रामस्य रावणः। शुभाम् रुचिरदन्तोष्ठीम् पूर्णचन्द्रनिभाननाम् आसीनाम् पर्णशालायाम् बाष्पशोकाभिपीडिताम्, सताम् पद्मपलाशाक्षीम् पीतकौशेयवासिनीम् अभ्यगच्छत वैदेहीम् हृष्टचेता निशाचरः। दृष्ट्वा कामशराविद्धो ब्रह्मघोषमुदीरयन् अब्रवीत् प्रश्रितम् वाक्यम् रहिते राक्षसाधिपः। तामुत्तमाम् त्रिलोकानाम् पद्महीनामिव श्रियम् बिभ्राजमानाम् वपुषा रावणः प्रशशंसः। रौप्यकाञ्चनवर्णाभे पीतकौशेयवासिनि कमलानाम् शुभाम् मालाम् पद्मिनीव च बिभ्रति। ह्रीः श्रीः कीर्तिः शुभा लक्ष्मी रप्सरा वा शुभानने, भूतिर्वा त्वम्बरारोहे रतिर्वा स्वैरचारिणी। समाः शिखरिणः स्निग्धाः पाण्डुरा दशनास्तव, विशाले विमले नेत्रे रक्तान्ते कृष्णतारके। विशालम् जघनम् पीन मूरूकरिकरोपमौ, एतावुपचितौ वृत्तौ संहतौ सम्प्रगल्भितौ। पीनोन्नतमुखौ कान्तौ स्निग्धतालफलोपमौ, मणिप्रवेकाभरणौ रुचिरौ ते पयोधरौ। चारुस्मिते चारुदति चारुनेत्रे विलासिनी, मनोहरसि मे रामे नदीकूलमिवाम्भसा। करान्तमितमध्यासि सुकेशे संहतस्तनि, नैव देवी न गन्धर्वी न यक्षी न च किन्नरी।
नैवं रूपा मया नारी दृष्टपूर्वा महीतले रूपमग्र्यं च लोकेषु सौकुमार्यं वयश्च ते इह वासश्च कान्तारे चित्तमुन्माथयन्ति मे सा प्रतिक्राम भद्रन्ते न त्वं वस्तुमिहार्हसि राक्षसानामयं वासो घोराणां कामरूपिणां प्रासादाग्राणि रम्याणि नगरोपवनानि च सम्पन्नानि सुगन्धीनि युक्त्या युक्तान्याचरितुं त्वया वरं माल्यं वरं गन्धं वरं वस्त्रं च शोभने भर्तारं च वरं मन्ये त्वद्युक्तमसि ते क्षणे का त्वं भवसि रुद्राणां मरुताम्बा शुचिस्मिते वसूनाम्बा वरारोहे देवता प्रतिभासि मे नेह गच्छति गन्धर्वा न देवा न च किन्नराः राक्षसानामयं वासः कथं तु त्वमिहागता इह शाखा मृगाः सिंहा द्वीपि व्याघ्रमृगा वृकाः ऋक्षास्तरक्षवः कङ्काः कथं तेभ्यो न बिभ्यसे मदान्वितानां घोराणां कुञ्जराणां तरस्विनां कथमेकामहारण्ये न बिभेषि बरानने कासि कस्य कुतश्च त्वं किं निमित्तं च दण्डकान् एकाचरसि कल्याणि घोरान् राक्षससेवितान् इति प्रशस्ता वैदेही रावणेन महात्मना द्विजातिवेषेण हितं दृष्ट्वा रावणमागतं सर्वैरतिथिसत्कारैः पूजयामास मैथिली उपानीयासनं पूर्वं पाद्येनाभिनिमन्त्र्य च अब्रवीत्सिद्धमित्येव तदा तं सौम्यदर्शनम् द्विजातिवेषेण समीक्ष्य मैथिली समागतं पात्रकुसुम्भधारिणम् अशक्यमुद्वेष्टमुपायदर्शना न्यमन्त्रयद्ब्राह्मणवत् तथा गतम् इयं वृषी ब्राह्मणकाममास्यता मिदं च पाद्यं प्रतिगृह्यतामिति इदं च सिद्धं वनजातमुत्तमं त्वदर्थमव्यग्रमिहोपभुज्यताम् निमन्त्र्यमाणः प्रतिपूर्णभाषिणीम् नरेन्द्रपत्नीं प्रसमीक्ष्य मैथिलीं प्रसह्य तस्याहरणे दृढं मनः समर्पयामास बधाय रावणः ततः सुवेशं मृगयागतं पतिं प्रतीक्षमाणा सह लक्ष्मणं तदा निरीक्षमाणा हरितं ददर्शत महद्वनं नैव तु रामलक्ष्मणौ ततः सुवेशं मृगयागतं पतिं प्रतीक्षमाणा सह लक्ष्मणं तदा निरीक्षमाणा हरितं ददर्श तत् महद्वनं नैव तु रामलक्ष्मणौ ततः सुवेशं मृगयागतं पतिं प्रतीक्षमाणा सह लक्ष्मणं तदा निरीक्षमाणा हरितं ददर्शतन् महद्वनं नैव तु रामलक्ष्मणौ इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे षट्चत्वारिंशत् सर्गः।